अथ षष्ठः सर्गः। त्रैर्बध्यमाना देवाश्च ऋषयश्च तपोधनाः भयार्ताः शरणं जग्मुर्देवदेवं महेश्वरम्। जगत्सृष्ट्यन्तकर्तारमजमव्यक्तरूपिणम् आधारं सर्वलोकानामाराध्यं परमं गुरुम्। ते समेत्य तु कामारिं त्रिपुरारिं त्रिलोचनम् ऊचुः प्राञ्जलयो देवा भयगद्गदभाषिणः। सुकेशपुत्रैर्भगवन् पितामहवरोद्धतैः प्रजाध्यक्ष प्रजाः सर्वा बाध्यन्ते रिपुवादनैः। शरणान्यशरण्यानि आश्रमाणि कृतानि नः स्वर्गाच्च देवान् प्रच्याभ्य स्वर्गे क्रीडन्ति देववत्। अहं विष्णुरहं रुद्रो ब्रह्माहं देवराडहम् अहं यमश्च वरुणश्चन्द्रोऽहं रविरप्यहम्। इति माली सुमाली च माल्यवांश्चैव राक्षसाः बाधन्ते समरोद्धर्षा ये च तेषां पुरःसराः। तन्नो देवभयार्तानामभयं दातुमर्हसि अशिवं वपुरास्थाय जहि वै देवकण्टकान्। इत्युक्तस्तु सुरैः सर्वैः कपर्दी नीललोहितः सुकेशं प्रति साक्षेपः प्राह देवगणान् प्रभुः। अहं तान्न हनिष्यामि ममाबध्याहि ते सुराः किं तु मन्त्रं प्रदास्यामि यो वै तान्निहनिष्यति। एतमेव समुद्योगं पुरस्कृत्य महर्षयः गच्छध्वं शरणं विष्णुं हनिष्यति स तान् प्रभुः। ततस्तु जयशब्देन प्रतिनन्द्य महेश्वरम् विष्णोः समीपमाजग्मुर्निशाचर भयार्दिताः। शङ्खचक्रधरं देवं प्रणम्य बहुमान्य च ऊचुः सम्भ्रान्तवद्वाक्यं सुकेशतनयान् प्रति। सुकेशतनयैर्देव स्त्रिभिस्त्रेताग्निसन्निभैः आक्रम्य वरदानेन स्थानान्यपहृतानि नः। लङ्कानाम पुरी दुर्गां त्रिकूटशिखरे स्थिता तत्र स्थिताः प्रबाधन्ते सर्वान्नः क्षणदाचराः। स त्वमस्मद्धितार्थाय जहितान् मधुसूदन शरणं त्वां वयं प्राप्ता गतिर्भव सुरेश्वर। चक्रकृत्तास्य कमलान् निवेदय यमाय वै भयेष्वभयदोऽस्माकं नान्योऽस्ति भवता विना। राक्षसान् समरे हृष्टान् सानुबन्धान् मदोद्धतान् नुदत्वं नो भयं देव निहारमिव भास्करः। इत्येवं दैवतैरुक्तो देवदेवो जनार्दनः अभयं भयदोरीणां दत्त्वा देवानुवाचः। सुकेशं राक्षसं जाने ईशानवरदर्पितं तांश्चास्य तनयान् जाने येषां ज्येष्ठः समाल्यवान्। तानहं समतिक्रान्त मर्यादान् राक्षसाधमान् निहनिष्यामि संक्रुद्धः
सुरा भवत विज्वराः। इत्युक्तास्ते सुराः सर्वे विष्णुना प्रभविष्णुना यथा वा संययुर्हृष्टाः प्रशंसन्तो जनार्दनम्। विबुधानां समुद्योगं माल्यवांस्तु निशाचरः श्रुत्वा तौ भ्रातरौ वीरा विदं वचनमब्रवीत्। अमरा ऋषयश्चैव संगम्य किल शङ्करम् अस्मद्वधं परीप्सन्त इदं वचनमब्रुवन्। शुकेशतनया देव वरदानबलोद्धताः बाधन्ते स्मान् समुद्रिक्ताः घोररूपाः पदे पदे। राक्षसैरभिभूताः स्मो न शक्ताः स्म प्रजापते स्वेषु सद्मसु संस्थातुं भयात्तेषां दुरात्मनाम्। तदस्माकं हितार्थाय जहितांश्च त्रिलोचन राक्षसानुहुङ्कृतेनैव दह प्रदहताम्बर। इत्येवं त्रिदशैरुक्तो निशम्यान्धकसूदनः शिरः करं च धुन्वान् इदं वचनमब्रवीत्। अवध्या मम ते देवाः सुकेशतनयारणे मन्त्रं तु वः प्रदास्यामि यस्तान् वै निहनिष्यति। योऽसौ चक्रगदापाणिः पीतवासा जनार्दनः हरिर्नारायण श्रीमान् शरणं तं प्रपद्यथ। हरादवाप्यते मन्त्रं कामारिमभिवाद्य च नारायणालयं प्राप्य तस्मै सर्वं न्यवेदयत्। ततो नारायणेनोक्ता देवा इन्द्रपुरोगमाः सुरारींस्तान् हनिष्यामि सुरा भवत निर्भयाः। देवानां भयभीतानां हरिणा राक्षसर्षभो प्रतिज्ञातो वधोऽस्माकं चिन्त्यतां यदिह क्षमम्। हिरण्यकशिपोर्मृत्युरन्येषां च सुरद्विषां नमुचिः कालनेमिश्च संलादो वीरसत्तमः। राधेयो बहुमायी च लोकपालोऽथ धार्मिकः यमलार्जुनौ च हार्दिक्यः शुम्भश्चैव निशुम्भकः। असुरा दानवाश्चैव सत्त्ववन्तो महाबलाः सर्वे समरमासाद्य न श्रूयन्ते पराजिताः। सर्वैः क्रतुशतैरिष्टं सर्वे मायाविदस्तथा सर्वे सर्वास्त्रकुशलाः सर्वे शत्रुभयङ्कराः। नारायणेन निहताः शतशोऽथ सहस्रशः एतज्ज्ञात्वा तु सर्वेषां क्षमं कर्तुमिहार्हथ। दुःखं नारायणं जेतुं यो नो हन्तुमिहेच्छति। ततः सुमाली माली च श्रुत्वा माल्यवतो वचः ऊचतुर्भ्रातरं ज्येष्ठमश्विना बिबभासवम्। स्वधीतं दत्तमिष्टं च ऐश्वर्यं परिपालितम् आयुर्निरामयं प्राप्तं सुधर्मः स्थापितः पथि। देवसागरमक्षोभ्यं शस्त्रैः समवगाह्य च जिताद्विषो इह प्रतिमास्तन्नो मृत्युकृतं भयम्। नारायणश्च रुद्रश्च शक्रश्चापि यमस्तथा अस्माकं प्रमुखे स्थातुं
सर्वे बिभ्यति सर्वदा। विष्णोर्द्वेषस्य नास्त्येव कारणं राक्षसेश्वर। देवानामेव दोषेण विष्णोः प्रचलितं मनः। तस्मादद्यैव सहिताः सर्वेऽन्योन्यसमावृताः देवानेव जिघांसामो येभ्यो दोषः समुत्थितः। एवं सम्मन्त्र्य बलिनः सर्वसैन्यमुपासिताः उद्योगं घोषयित्वा तु सर्वे नैरृतपुङ्गवाः। युद्धाय निर्ययुः क्रुद्धाः जम्भभृत्रादयो यथा। इति ते राम सम्मन्त्र्य सर्वोद्योगेन राक्षसाः। युद्धाय निर्ययुः सर्वे महाकाया महाबलाः स्यन्दनैर्वारणैश्चैव हयैश्च करिसन्निभैः खरैर्गोभिरथोष्ट्रैश्च शिंशुमारैर्भुजङ्गमैः मकरैः कच्छपैर्मीनैर्विहङ्गैर्गरुडोपमैः सिंहैर्व्याघ्रैर्बराहैश्च श्रीमरैश्चमरैरपि त्यक्त्वा लङ्कां गताः सर्वे राक्षसा बलगर्विताः। प्रयाता देवलोकाय योद्धुं दैवतशत्रवः लङ्काभिपर्ययं दृष्ट्वा यानि लङ्कालयान्यथ। भूतानि भयदर्शीनि विमनस्कानि सर्वशः रथोत्तमैरुह्यमानाः शतशोऽथ सहस्रशः। प्रयाता राक्षसास्तूर्णं देवलोकं प्रयत्नतः रक्षसामेव मार्गेण दैवतान्यपचक्रमुः। भूतानि भयदर्शीनि विषमस्थानि सर्वशः भौमाश्चैवान्तरिक्षाश्च कालाज्ञप्ता भयावहाः उत्पाता राक्षसेन्द्राणामभावाय समुत्थिताः। अस्थीनि मेघा बभृषु रुष्णं शोणितमेव च बेलां समुद्राश्चोत्क्रान्ताश्चेलुश्चाप्यथ भूधराः। अट्टहासान् विमुञ्चन्तो घननादसमस्वनाः वाष्यन्त्यश्च शिवास्तत्र दारुणं घोरदर्शनाः। सम्पतत्यथ भूतानि दृश्यन्ते च यथाक्रमं गृध्रचक्रं महच्चात्र प्रज्वालोद्गारिभिर्मुखैः। रक्षोगणस्योपरिष्टात् परिभ्रमति कालवत् कपोता रक्तपादाश्च सारिका विद्रुता ययुः। काकावाश्यन्ति तत्रैव बिडालाय द्विपादिकाः उत्पातांस्ताननादृत्य राक्षसा बलदर्पिताः। यान्त्येव न निवर्तन्ते मृत्युपाशाबपाशिताः माल्यवांश्च सुमाली च माली च सुमहाबलः। पुरस्सरा राक्षसानां ज्वलिता इव पावकाः माल्यवन्तं दुते सर्वे माल्यवन्तमिवाचलम्। निशाचरा आश्रयन्ति धातारमिव देवताः तद्बलं राक्षसेन्द्राणां महाभ्रघननादितम्। जयेप्सया देवलोकं ययौ मालिवशे स्थितं राक्षसानां समुद्योगं तं तु नारायणः प्रभुः। देवदूतादुपश्रुत्य
चक्रे युद्धे तदामनः ससज्जायुधतूणीरो वैनतेयो परिस्थितः आसाद्य कवचं दिव्यं सहस्रार्कसमद्युति आबध्य शरसम्पूर्णे इषुधि विमले तदा श्रोणिसूत्रं च खड्गं च विमलं कमले क्षणः शङ्खचक्रगदाशार्ङ्ग खड्गांश्चैव वरायुधान् सम्पूर्णं गिरिशङ्काशं वैनतेयमथा स्थितः राक्षसानामभावाय ययौ तूर्णतरं प्रभुः सुपर्णपृष्ठे सबभौ श्यामः पीताम्बरो हरिः काञ्चनस्य गिरेः शृङ्गे सत्तडितो यदो यथा ससिद्धदेवर्षिमहोरगैश्च गन्धर्वयक्षैरुपगीयमानः सभाससादासुरसैन्यशत्रुश्चकाशि शार्ङ्गायुधशङ्खपाणिः सुपर्णपक्षानिलनुन्नपक्षम् भ्रमत्पताकं प्रविकीर्णशस्त्रम् चचाल तद्राक्षसराजसैन्यं चलोपमं नीलमिवाचलाग्रम् तताशितैः शोणितमांसरूषितैर्युगान्तवैश्वानरतुल्यविग्रहैः निशाचराः सम्परिवार्य माधवम् वरायुधैर्निर्बिबिधुः सहस्रशः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षष्ठः सर्गः। अथ सप्तमः सर्गः। नारायणगिरिं ते तु गर्जन्तो राक्षसाम्बुदाः अर्दयन्तोऽस्त्रवर्षेण वर्षेणेवाद्रिमम्बुदाः श्यामावदातस्तैर्विष्णुर्नीलैर्नक्तञ्चरोत्तमैः भृतोञ्जनगिरीवायं वर्षमाणैः पयोधरैः शलभा इव केदारं मशका इव पावकं यथामृतघटं दंशा मकरा इव चार्णवम् तथा रक्षो धनुर्मुक्ता वज्रानिलमनोजवाः हरिं विशन्ति स्म शरा लोका इव विपर्यये स्यन्दनैः स्यन्दनगता गजैश्च गजमूर्धगाः अश्वारोहास्तथाश्वैश्च पादाताश्चाम्बरे स्थिताः राक्षसेन्द्रागिरिनिभाः शरैः शक्तृष्टितोमरैः निरुच्छ्वासं हरिं चक्रुः प्राणायामा इव द्विजम् निशाचरैस्ताड्यमानो मीनैरिव महोदधि शार्ङ्गमायम्य दुर्धर्षो राक्षसेभ्यो सृजच्छरान् शरैः पूर्णायतोत्सृष्टैर्वज्रकल्पैर्मनोजवैः चिच्छेद विष्णुर्निशितैः शतशोऽथ सहस्रशः विद्राव्य शरवर्षेण वर्षं वायुरिवोत्थितम् पाञ्चजन्यं महाशङ्खं प्रदद्मौ पुरुषोत्तमः सोऽम्बुजो हरिणाद्मातः सर्वप्राणेन शङ्खराट् ररास भीमनिर्राद स्त्रैलोक्यं व्यथयन्निव शङ्खराजरवः सोऽथ
त्रासयामास राक्षसान् मृगराज इवारण्ये समदानिव कुञ्जरान् न शेकुरश्वाः संस्थातुम् विमदाः कुञ्जराभवन् स्यन्दनेभ्यश्च्युता वीराः शङ्खरावितदुर्बलाः शार्ङ्गचापविनिर्मुक्ता वज्रतुल्याननाः शराः विदार्यतानि रक्षांसि सुपुङ्खा विविशुः क्षितिम् भिद्यमानाः शरैः सङ्घे नारायणकरच्युतैः निपेतु राक्षसा भूमौ शैला वज्रहता इव व्रणानि परगात्रेभ्यो विष्णुचक्रकृतानि अश्रिक्षरन्ति धाराभिः स्वर्णधारा इवाचलाः शङ्खराजरवश्चापि शार्ङ्गचापरवस्तथा राक्षसानां रवांश्चापि ग्रसते वैष्णवो रवः तेषां शिरोधरान् धूतान् शरध्वजधनूंषि च रथान् पताकांस्तूणीरांश्चिच्छेदोऽस हरिः शरैः सूर्यादिवकरा घोरा भार्योघा इव सागरात् पर्वतादिव नागेन्द्रा धारौघा इव चाम्बुदात् तथा शार्ङ्गविनिर्मुक्ताः शरा नारायणेरितात् निर्धावन्ती शवस्तूर्णम् शतशोऽथ सहस्रशः शरभेण यथा सिंहाः सिंहेनाद्विरदा यथा द्विरदेन यथा व्याघ्रा व्याघ्रेण द्वीपिनो यथा द्वीपिनेव यथा श्वानः शुनामार्जारको यथा मार्जारेण यथा सर्पाः सर्पेण च यथा खवः तथा ते राक्षसाः सर्वे विष्णुना प्रभविष्णुना द्रवन्ति द्राविताश्चान्ये शायिताश्च महीतले राक्षसानां सहस्राणि निहत्य मधुसूदनः बारिजं पूरयामास तोयदं सुरराडिव नारायण शरत्रस्तं शङ्खनाद सुविह्वलं ययौ लङ्कामभिमुखं प्रभग्नं राक्षसं बलम् प्रभग्ने राक्षसबले नारायण शराहते सुमाली शरवर्षेण निववार रणे हरिम् सतुतं छादयामास निहार इव भास्करम् राक्षसाः सत्त्वसम्पन्नाः पुनर्धैर्यसमादधुः अथ सोऽभ्यपतद्रोषात् राक्षसो बलदर्पितः महानादं प्रकुर्वाणो राक्षसान् जीवयन्निव उत्क्षिप्य लम्बाभरणम् ध्वन्वन् करमिषद्विपः ररास राक्षसो हर्षात् सतटितोयदो यथा सुमालेर्नर्दतस्तस्य शिरोज्ज्वलितकुण्डलम् चिच्छेदयन्तुरश्वाश्च भ्रान्तास्तस्य तु रक्षसः तैरश्वैर्भ्राम्यते भ्रान्तैः सुमाली राक्षसेश्वरः इन्द्रियाश्वैः परिभ्रान्तैर्धृतिहीनो यथा नरः ततो विष्णुं महाबाहुं प्रपतन्तं रणादिरे हृते सुमालेरश्वैश्च रथे विष्णुरथं प्रति माली चाभ्यद्रवद्युक्तः प्रगृह्य सशरासनम्।
मालेर्धनुश्च्युता बाणाः कार्तस्वरविभूषिताः बिभिषुर्हरिमासाद्य क्रौञ्चम् पत्ररथा इव अर्द्यमानः शरैः सोऽथ मालिमुक्तैः सहस्रशः चुक्षुवेन रणे विष्णुर्जितेन्द्रिय इवाधिभिः कथमौर्वीस्वनम् कृत्वा भगवान् भूतभावनः मालिनम् प्रति बाणौघान् ससर्जासि गदाधरः ते मालिदेहमासाद्य वज्रविद्युत्प्रभाः शराः इवन्ति रुधिरम् तस्य नागा इव सुधारसम् मालिनम् विमुखम् कृत्वा शङ्खचक्रगदाधरः मालिमौलिम् ध्वजम् चापि बाजिनश्चाप्यपातयत् विरथस्तु गदाम् गृह्य मालीनक्तम् चरोत्तमः आपुप्लुवे गदापाणिर्गिर्यग्रादिव केसरी गदया गरुडेशान मीशानमिव चान्तकः ललाटदेशेभ्यानद् वज्रेणेन्द्रो यथाचलम् गदयाभिहतस्तेन मालिना गरुडो भृशम् रणात् पराङ्मुखम् देवम् कृतवान् वेदनातुरः पराङ्मुखे कृते देवे मालिना गरुडेन वै उदतिष्ठन् महान् शब्दो रक्षसामभिनर्दताम् रक्षसाम् रुवताम् रावम् श्रुत्वा हरिहयानुजः तिर्यगास्थाय संक्रुद्धः पक्षीशे भगवान् हरिः पराङ्मुखोऽप्युत्ससर्ज मालेश्चक्रम् जिघांसया तत्सूर्यमण्डलाभासम् स्वभासा भासयन्नवः कालचक्रनिभम् चक्रम् मालेः शीर्षमपातयत् तच्छिरो राक्षसेन्द्रस्य चक्रोत्कृत्तम् विभीषणम् प्रपातरुधिरोद्गारि पुरा राहुशिरो यथा ततः सुरैः सम्प्रहृष्टैः सर्वप्राणसमीरितः सिंहनादरवो मुक्तः साधु देवेति वादिभिः मालिनम् निहतम् दृष्ट्वा सुमाली माल्यवानपि सबलौ शोकसन्तप्तौ लङ्कामेव प्रधावितौ गरुडस्तु समाश्वस्तः सन्निवृत्य यथा पुरा राक्षसान् द्रावयामास पक्षपातेन कोपितः चक्रकृत्तास्य कमला गदा सञ्चूर्णितो रसः लाङ्गलप्लवितग्रीवा मुसलैर्भिन्नमस्तकाः केचिच्चैवासिनाच्छिन्ना स्तथान्ये शरताडिताः निपेतुरम्बरात्तूर्णम् राक्षसाः सागराम्भसि नारायणोऽपि शुभराशनीभिर्विदारयामास धनुर्विमुक्तैः नक्तञ्चरान् धूतविमुक्तकेशान् यथा शनीभिः सतडिन्महाभ्रः भिन्नादपत्रम् पतमानशस्त्रम् शरैरपध्वस्तविनीतवेषम् विनिश्रितान्त्रम् भयलोलनेत्रम् बलम् तदुन्मत्ततरम् बभूव सिंहार्दितानामिव कुञ्जराणाम् निशाचराणाम् सकुञ्जराणाम् रवाश्च वेगाश्च समम् बभूवुः पुराणसिंहेन विमर्दितानाम् ते वार्यमाणा
हरिबाणजालैः स्वबाणजालानि समुत्सृजन्तः धावन्ति नक्तञ्चरकालमेघा वायुप्रणुन्ना इव कालमेघाः चक्रप्रहारैर्विनिकृत्य शीर्षाः सञ्चूर्णिताङ्गाश्च गदाप्रहारैः असि प्रहारैर्द्विविधा विभिन्ना पतन्ति शैला इव राक्षसेन्द्राः विलम्बमानैर्मणिहारकुण्डलैर्निशाचरैर्नीलबलाः कोपमैः निपात्यमानैर्ददृशै निरन्तरम् निपात्यमानैरिव नीलपर्वतैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे सप्तमः सर्गः। अथ अष्टमः सर्गः। हन्यमाने बले तस्मिन् पद्मनाभेन पृष्ठतः माल्यवान् सन्निवृत्तोऽथ बेलामेत्यैवार्णवः संरक्तनयनः क्रोधात् चलन्मौलिर्निशाचरः पद्मनाभमिदं प्राह वचनं पुरुषोत्तमम्। नारायण न जानीषे क्षात्रधर्मं पुरातनम् अयुद्धमनसो भीतानस्मान् हंसि यथेतरः पराङ्मुखपदं पापं यः करोति सुरेश्वर सो हन्तानागतः स्वर्गं लभते पुण्यकर्मणाम्। युद्धश्रद्धा तवा तेऽस्ति शङ्खचक्रगदाधर अहं स्थितोऽस्मि पश्यामि बलं दर्शय यत्तव। माल्यवन्तं स्थितं दृष्ट्वा माल्यवन्तमिवाचलम् उवाच राक्षसेन्द्रं तं देवराजानुजो बली। युष्मत्तो भयभीतानां देवानां वै मया भयम् राक्षसोत्सादनं दत्तं तदेतदनुपाल्यते। प्राणैरपि प्रियं कार्यं देवानां हि सदा मया सोऽहं वो निहनिष्यामि रसातलगतानपि। देवदेवं ब्रुवाणं तं रक्ताम्बुरुहलोचनं शक्त्या बिभेद संक्रुद्धो राक्षसेन्द्रो भुजान्तरे। माल्यवद्भुज निर्मुक्ता शक्तिर्घण्टा कृतस्वना हरेरुरसि बभ्राज मेघस्थेव शताहृदा। ततस्तामेव चोत्कृष्य शक्तिं शक्तिधर प्रियः माल्यवन्तं समुद्दिश्य चिक्षेपाम्बुरुहे क्षणः। स्कन्धोत्सृष्टेव सा शक्तिर्गोविन्दकर निःश्रिता काङ्क्षन्ती राक्षसं प्रायान् मौल्के वाञ्जनाचलम्। सा तस्योरसि विस्तीर्णे हारभाराबभासिते आपतत् राक्षसेन्द्रस्य गिरिकूट इवाशनिः। तया भिन्नतनुत्राणः प्राविशद्विपुलं तमः माल्यवान् पुनराश्वस्त तस्थौ गिरिरिवाचलः। ततः कालायसं शूलं कण्टकैर्बहुभिश्चितम् प्रगृह्याभ्यहनद्देवं स्तनयोरन्तरे दृढम्। तथैव रणरक्तस्तु मुष्टिना वासवानुजं ताडयित्वा धनुर्मात्रमपक्रान्तो निशाचरः। ततोऽम्बरे महान् शब्दः साधु साध्विति चोत्थितः
आहत्य राक्षसो विष्णुं गरुडं चाप्यताडयत्। वैनतेयस्ततः क्रुद्धः पक्षपातेन राक्षसं व्यपोहद्बलवान् वायुः शुष्कपर्णचयं यथा। द्विजेन्द्रपक्षपातेन द्रावितं दृश्यपूर्वजं सुमाली स्वबलैः सार्धं लङ्कामभिमुखो ययौ। पक्षपातबलोद्धूतो माल्यवानपि राक्षसः स्वबलेन समागम्य ययौ लङ्कां ह्रियावृतः। एवं ते राक्षसा राम हरिणा कमलेक्षण बहुशः संयुगे भग्ना हतप्रवरनायकाः। अशक्नुवन्तस्ते विष्णुं प्रतियोद्धुं बलार्दिताः त्यक्त्वा लङ्कां गता वस्तुं पातालं सह पत्न्यः। सुमालिनं समासाद्य राक्षसं रघुसत्तम स्थिताः प्रख्यातवीर्यास्ते वंशे सालकटङ्कटे। ये त्वया निहतास्ते तु पौलस्त्या नाम राक्षसाः सुमाली माल्यवान् माली ये च तेषां पुरस्सराः। सर्व एते महाभागा रावणाद् बलवत्तराः। न चान्यो राक्षसान् हन्ता सुरारीन् देवकण्टकान् ऋते नारायणं देवं शङ्खचक्रगदाधरम्। भवान् नारायणो देवश्चतुर्बाहुः सनातनः राक्षसान् हन्तुमुत्पन्नो यजय्यः प्रभुरव्ययः। नष्टधर्मव्यवस्थानां काले काले प्रजाकरः उत्पद्यते दस्युवधे शरणागतवत्सलः। एषा मया तव नराधिपराक्षसानामुत्पत्तिरद्य कथिता सकला यथावत्। भूयो निबोध रघुसत्तम रावणस्य जन्म प्रभावमतुलं ससुतस्य सर्वम्। चिरात् सुमाली व्यचरद् रसातलं स राक्षसो विष्णुभयार्दितस्तदा। पुत्रैश्च पौत्रैश्च समन्वितो बली ततस्तु लङ्कामवसद्धनेश्वरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे अष्टमः सर्गः। अथ नवमः सर्गः। कस्यचित्त्वथ कालस्य सुमाली नाम राक्षसः रसातलान् मर्त्यलोकं सर्वं वै विचचारः। नीलजीमूतसङ्काश स्तप्तकाञ्चनकुण्डल कन्यां दुहितरं गृह्य विना पद्ममिव श्रियम्। राक्षसेन्द्रः स तु तदा विचरन् वै महीतले तदा पश्यत्स गच्छन्तं पुष्पकेण धनेश्वरम्। गच्छन्तं पितरं द्रष्टुं पुलस्त्यतनयं विभुं तं दृष्ट्वा मरसङ्काशं गच्छन्तं पावकोपमम्। रसातलं प्रविष्टः सन् मर्त्यलोकात् स विस्मयः इत्येवं चिन्तयामास राक्षसानां महामतिः। किं कृत्वा श्रेय इत्येवं वर्धेमहि कथं वयं नीलजीमूतशङ्कासस्तप्तकाञ्चनकुण्डलः। राक्षसेन्द्रः स तु तदा
चिन्तयन् सुमहामतिः अथाब्रवीत् सुतां रक्षः कैकसीं नाम नामतः। पुत्री प्रदानकालोऽयं यौवनं व्यतिवर्तते प्रत्याख्यानाच्च भीतैस्त्वं न वरैः परिगृह्यसे। तत्कृते च वयं सर्वे यन्त्रिता धर्मबुद्धयः त्वं हि सर्वगुणोपेता श्रीः साक्षादिव पुत्रिके। कन्यापितृत्वं दुःखं हि सर्वेषां मानकाङ्क्षिणां न ज्ञायते च कः कन्यां वरयेदिति कन्यके। मातुः कुलं पितृकुलं यत्र चैव च दीयते कुलत्रयं सदा कन्यां संशये स्थाप्य तिष्ठति। सा त्वं मुनिवरं श्रेष्ठं प्रजापतिकुलोद्भवं भज विश्रवशं पुत्रि पौलस्त्यं वरय स्वयम्। ईदृशास्ते भविष्यन्ति पुत्राः पुत्रिण संशयः तेजसा भास्करसमो यादृशोऽयं धनेश्वरः। सा तु तद्वचनं श्रुत्वा कन्यका पितृगौरवात् तत्र गत्वा च सा तस्थौ विश्रवा यत्र तप्यते। एतस्मिन्नन्तरे राम पुलस्त्यतनयो द्विजः अग्निहोत्रमुपातिष्ठच्चतुर्थ इव पावकः। अविचिन्त्य तु तां बेलां दारुणां पितृगौरवात् उपश्रित्याग्रतस्तस्य चरणाधोमुखी स्थिता। विलिखन्ति मुहुर्भूमि मङ्गुष्ठाग्रेण भामिनी स तु तां वीक्ष्य शुश्रोणीं पूर्णचन्द्रनिभाननाम्। अब्रवीत् परमोदारो दीप्यमानां स्वतेजसा भद्रे कस्यासि दुहिता कुतो वा त्वमिहागता। किं कार्यं कस्य वा हेतोस्तत्त्वतो ब्रूहि शोभने। एवमुक्ता तु सा कन्या कृताञ्जलिरथा ब्रवीत् आत्मप्रभावेण मुने ज्ञातुमर्हसि मे मतम्। किं तु मां विद्धि ब्रह्मर्षे शासनात् पितुरागतां कैकसी नाम नाम्नां शेषं त्वं ज्ञातुमर्हसि। स तु गत्वा मुनिर्ध्यानं वाक्यमेतदुवाच विज्ञातं ते मया भद्रे कारणं यन्मनोगतम्। सुताभिलाषो मत्तस्ते मत्तमातङ्गगामिनी दारुणायां तु वेलायां यस्मात् त्वं मामुपास्थिता। शृणु तस्मात् सुतान् भद्रे यादृशान् जनयिष्यसि दारुणान् दारुणाकारान् दारुणाभिजनप्रियान्। प्रसविष्यसि शुश्रोणि राक्षसान् क्रूरकर्मणः सा तु तद्वचनं श्रुत्वा प्रणिपत्याब्रवीद्वचः। भगवन्नीदृशान् पुत्रान् स्वत्तोऽहं ब्रह्मवादिनः नेच्छामि सुदुराचारान् प्रसादं कर्तुमर्हसि। कन्यया त्वेव मुक्तस्तु विश्रवा मुनिपुङ्गवः उवाच कैकसीं भूयः पूर्णेन्दुरिवरोहिणीम्। पश्चिमो यस्तव सुतो भविष्यति सुहानने मम वंशानुरूपः स धर्मात्मा च न संशयः। एवमुक्ता तु सा कन्या रामकालेन केनचित् जनयामास बीभत्सं रक्षोरूपं सुदारुणम्। दशग्रीवं महादंष्ट्रं नीलाञ्जनचयोपमं ताम्रोष्ठं 20 भुजं
महास्यं दीप्तमूर्धजम् तस्मिन् जाते ततस्तस्मिन् सज्ज्वालकबलाः शिवाः क्रव्यादाश्चापसव्यानि मण्डलानि प्रचक्रमुः बवर्षरुधिरं देवो मेघाश्च खरनिस्वनाः प्रबभौ न च सूर्यो वै महोल्काश्चापतन् भुवि चकम्पे जगति चैव बभुर्बाताः सुदारुणाः अक्षोभ्यः क्षुभितश्चैव समुद्रः सरितां पतिः अथ नामाकरोत्तस्य पितामहसमः पिता दशग्रीवः प्रसूतोऽयम् दशग्रीवो भविष्यति तस्य त्वनन्तरं जातः कुम्भकर्णो महाबलः प्रमाणाद्यस्य विपुलं प्रमाणं नेह विद्यते ततः शूर्पणखा नाम संयज्ञे विकृतानना विभीषणश्च धर्मात्मा कैकस्याः पश्चिमः सुतः तस्मिन् जाते महासत्त्वे पुष्पवर्षं पपातः नवस्थाने दुन्दुभयो देवानां प्राणदंस्तथा वाक्यं चैवान्तरिक्षे च साधु साध्विति तत्तदा तौ तु तत्र महारण्ये बभृधाते महोजसौ कुम्भकर्णदशग्रीवौ लोकोद्वेगकरौ तदा कुम्भकर्णः प्रमत्तस्तु महर्षीन् धर्मवत्सलान् त्रैलोक्ये नित्यासन्तुष्टो भक्षयन् विचचारः विभीषणस्तु धर्मात्मा नित्यं धर्मव्यवस्थितः स्वाध्यायनियताहार उवास विजितेन्द्रियः अथ वैश्रवणो देवस्तत्र कालेन केनचित् आगतः पितरं द्रष्टुं पुष्पकेण धनेश्वरः तं दृष्ट्वा कैकसी तत्र ज्वलन्तमिव तेजसा आगम्य राक्षसी तत्र दशग्रीवमुवाचः पुत्र वैश्रवणं पश्य भ्रातरं तेजसावृतम् भ्रातृभावे समे चापि पश्यात्मानं त्वमीदृशम् दशग्रीव तथा यत्नं कुरुष्वामित विक्रम यथा त्वमपि मे पुत्र भवेद्वैश्रवणोपमः मातुस्तद्वचनं श्रुत्वा दशग्रीवः प्रतापवान् अमर्षमतुलं लेभे प्रतिज्ञां चाकरोत्तदा सत्यं ते प्रतिजानामि भ्रातृतुल्योऽधिकोऽपि वा भविष्याम्योजसा चैव सन्तापं त्यज हृद्गतम् ततः क्रोधेन तेनैव दशग्रीवः सहानुजः चिकीर्षुर्दुष्करं कर्म तपसे धृतमानसः प्राप्स्यामि तपसा काममिति कृत्वाध्यवस्य च आगच्छादात्मसिद्ध्यर्थं गोकर्णस्याश्रमं शुभम् स राक्षसस्तत्र सहानुजस्तदा तपश्चचारातुलमुग्रविक्रमः अतोषयच्चापि पितामहं विभुम् ददौ सतुष्टश्च वराञ्जयावहान् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे नवमः सर्गः। अथ दशमः सर्गः। अथाब्रवीन्मुनिं रामः
कथं ते भ्रातरो वने कीदृशं तु तदा ब्रह्मंस्तपस्ते पुर्महाबलाः अगस्त्यस्त्वब्रवीत् तत्र रामं सुप्रीतमानसं तांस्तान् धर्मविधींस्तत्र भ्रातरस्ते समाविशन् कुम्भकर्णस्ततो यत्तो नित्यं धर्मपथे स्थितः तताप ग्रीष्मकाले तु पञ्चाग्नीन् परितः स्थितः मेघाम्बुसिक्तो वर्षासु वीरासनमसेवत नित्यं च शिशिरे काले जलमध्यप्रतिश्रयः एवं वर्षसहस्राणि दश तस्यापचक्रमुः धर्मे प्रयतमानस्य सत्पथे निष्ठितस्य च विभीषणस्तु धर्मात्मा नित्यं धर्मपरः शुचिः पञ्चवर्षसहस्राणि पादेनैकेन तस्थिवान् समाप्ते नियमे तस्य न नृतुश्चाप्सरो गणाः पपात पुष्पवर्षं च तुष्टुवश्चापि देवताः पञ्चवर्षसहस्राणि सूर्यं चैवान्ववर्तत तस्थौ चोर्ध्वशिरो बाहुः स्वाध्याये धृतमानसः एवं विभीषणस्यापि स्वर्गस्थस्यैव नन्दने दशवर्षसहस्राणि गतानि नियतात्मनः दशवर्षसहस्रं तु निराहारो दशाननः पूर्णे वर्षसहस्रे तु शिरश्चाग्नौ जुहावसः एवं वर्षसहस्राणि नवतस्यातिचक्रमुः शिरांशि नव चाप्यस्य प्रविष्टानि हुताशनम् अथ वर्षसहस्रे तु दशमे दशमं शिरः चेत्तु कामे दशग्रीवे प्राप्तस्तत्र पितामहः पितामहस्तु सुप्रीतः सार्धं देवैरुपस्थितः तव तावद्दशग्रीव प्रीतोऽस्मीत्यभ्यभाषत शीघ्रं वरय धर्मज्ञ वरो यस्तेऽभिकाङ्क्षितः कं ते कामं करोम्यद्य न वृथा ते परिश्रमः अथाब्रवीद्दशग्रीवः प्रहृष्टेनान्तरात्मना प्रणम्य शिरसा देवं हर्षगद्गदया गिरा भगवन् प्राणिनां नित्यं नान्यत्र मरणाद्भयं नास्ति मृत्युसमः शत्रु रमरत्वमहं वृणे एवमुक्तस्तदा ब्रह्मा दशग्रीवमुवाच नास्ति सर्वामरत्वं ते वरमन्यं वृणीष्व मे एवमुक्ते तदा राम ब्रह्मणा लोककर्तृणा दशग्रीव उवाचेदं कृताञ्जलिरथाग्रतः सुपर्णनागयक्षाणां दैत्यदानवरक्षसाम् अवध्योऽहं प्रजाध्यक्ष देवतानां च शाश्वत न हि चिन्ता ममान्येषु प्राणिष्वमरपूजित तृणभूता हि ते मन्ये प्राणिनो मानुषादयः एवमुक्तस्तु धर्मात्मा दशग्रीवेण रक्षसा उवाच वचनं देवः सर्वदेवैः पितामहः भविष्यत्येवमेतत्ते वचो राक्षसपुङ्गव एवमुक्त्वा तु तं राम दशग्रीवं पितामहः
शृणु चापि वरो भूयः प्रीतस्येह शुभो मम हुतानि यानि शीर्षाणि पूर्वमग्नौ त्वया नघ पुनस्तानि भविष्यन्ति तथैव तव राक्षस वितरामीह ते सौम्य वरं चान्यं दुरासदम् छन्दतस्तव रूपं च मनसा यद्यथेप्सितम् एवं पितामहोक्तस्य दशग्रीवस्य रक्षसः अग्नौ हुतानि शीर्षाणि पुनस्तान्युत्थितानि वै एवमुक्त्वा तु तं रामं दशग्रीवं पितामहः विभीषणमथोवाच वाक्यं लोकपितामह विभीषण त्वया वत्स धर्मसंहितबुद्धिना परितुष्टोऽस्मि धर्मात्मन् वरं वरय सुब्रत विभीषणस्तु धर्मात्मा वचनं प्राह साञ्जलिः वृतः सर्वगुणैर्नित्यं चन्द्रमा रश्मिभिर्यथा भगवन् कृतकृत्योऽहं यन्मे लोकगुरुः स्वयं प्रीतेन यदि दातव्यो वरो मे शृणु सुब्रत परमापद्गतस्यापि धर्मे मम मतिर्भवेत् अशिक्षितं च ब्रह्मास्त्रं भगवन् प्रतिभातु मे या मे जायते बुद्धिर् येषु येष्वाश्रमेषु च सा भवतु धर्मिष्ठा तं धर्मं च पालये एष मे परमोदारो वरः परमको मतः न हि धर्माभिरक्तानां लोके किञ्चन दुर्लभम् पुनः प्रजापतिः प्रीतो विभीषणमुवाचः धर्मिष्ठस्त्वं यथा वत्स तथा चैतद्भविष्यति यस्माद् राक्षसयोनौ ते जातस्यामित्रनाशन नाधर्मे जायते बुद्धि रमरत्वं ददामि ते इत्युक्त्वा कुम्भकर्णाय वरं दातुमवस्थितम् प्रजापतिं सुराः सर्वे वाक्यं प्राञ्जलयो ब्रुवन् न तावत् कुम्भकर्णाय प्रदातव्यो वरस्त्वया जानीषे हि यथा लोकान् स्त्रासयत्येष दुर्मतिः नन्दनेऽप्सरसः सप्त महेन्द्रानुचरा दश अनेन भक्षिता ब्रह्मन् ऋषयो मानुषास्तथा अलब्धवरपूर्वेण यत्कृतं राक्षसेन तु यद्येष वरलब्धा स्यात् भक्षयेद् भुवनत्रयम् वरव्याजेन मोहोऽस्मै दीयताममितप्रभो लोकानां स्वस्ति चैवं स्यात् भवेदस्य च सम्मतिः एवमुक्तः सुरैर्ब्रह्मा चिन्तयत् पद्मसम्भवः चिन्तितानोपतस्थेस्य पार्श्वं देवी सरस्वती प्राञ्जलिः सा तु पार्श्वस्था प्राह वाक्यं सरस्वती इयमस्म्यागता देव किं कार्यं करवाण्यहम् प्रजापतिस्तुतां प्राप्तां प्राह वाक्यं सरस्वतीम् वाणित्वं राक्षसेन्द्रस्य भव वाग्देवतेप्सिता तथेत्युक्त्वा प्रविष्टा सा प्रजापतिरथाब्रवीत् कुम्भकर्णमहाबाहो वरं वरययो मतः कुम्भकर्णस्तु तद्वाक्यं श्रुत्वा वचनमब्रवीत् स्वप्तुं वर्षाण्यनेकानि देवदेव ममेप्सितम् एवमस्तुति
तं चोक्त्वा प्रायाद् ब्रह्मासुरैः समम्। देवी सरस्वती चैव राक्षसं तं जहौ पुनः ब्रह्मणा सह देवेषु गतेषु च नभस्थलम्। विमुक्तोऽसौ सरस्वत्या स्वां संज्ञां च ततो गतः कुम्भकर्णस्तु दुष्टात्मा चिन्तयामास दुःखितः। ईदृशं किमिदं वाक्यं ममाद्य वदनाच्युतम् अहं व्यामोहितो देवैरिति मन्ये तदागतैः। एवं लब्धवराः सर्वे भ्रातरो दीप्ततेजसः श्लेष्मातकवनं गत्वा तत्र ते न्यवसन् सुखम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 10मः सर्गः। अथ 11 सर्गः। सुमालेबरलब्धांस्तु ज्ञात्वा चैतान् निशाचरान् उदतिष्ठद्भयं त्यक्त्वा सानुगः सरसातलात्। मारीचश्च प्रहस्तश्च विरूपाक्षो महोदरः उदतिष्ठन् सुसंरब्धाः सचिवास्तस्य रक्षसः। सुमाली सचिवैः सार्धं वृतो राक्षसपुङ्गवैः अभिगम्य दशग्रीवं परिष्वज्येदमब्रवीत्। दिष्ट्या ते वत्स सम्प्राप्तः चिन्तितोऽयं मनोरथः यस्त्वं त्रिभुवनश्रेष्ठान् लब्धवान् वरमुत्तमम्। यत्कृते च वयं लङ्कां त्यक्त्वा यातारसातलं तद्गतं नो महाबाहो महद्विष्णुकृतं भयम्। असकृत् तद्भयाद् भग्नाः परित्यज्य स्वमालयम् विद्रुताः सहिताः सर्वे प्रविष्टाः स्म रसातलम्। अस्मदीया च लङ्केयम् नगरी राक्षसोषिता निवेशिता तव भ्रात्रा धनाध्यक्षेण धीमता। यदि नामात्र शक्यं स्यात् साम्नादानेन वा नघ तरसा वा महाबाहो प्रत्यानेतुं कृतं भवेत्। त्वं च लङ्केश्वरस्तात भविष्यसि न संशयः त्वया राक्षसवंशोऽयं निमग्नोऽपि समुद्धृतः। सर्वेषां नः प्रभुश्चैव भविष्यसि महाबल अथाब्रवीद्दशग्रीवो मातामहमुपस्थितम्। वित्तेषो गुरुरस्माकं नार्हसे वक्तुमीदृशम् साम्ना हि राक्षसेन्द्रेण प्रत्याख्यातो गरीयसा। किञ्चिन्नाह तदा रक्षो ज्ञात्वा तस्य चिकीर्षितम् कस्यचित्त्वथ कालस्य वसन्तं रावणं ततः। उक्तवन्तं तथा वाक्यं दशग्रीवं निशाचरः प्रहस्तः प्रश्रितं वाक्यमिदमाह सकारणम्। दशग्रीव महाबाहो नार्हसे वक्तुमीदृशम् सौभ्रात्रं नास्ति शूराणां
शृणु चेदं वचो मम। अदितिश्चैव भगिन्यौ सहिते हिते भार्ये परमरूपिण्यौ कश्यपस्य प्रजापतेः। अदितिर्जनयामास देवांस्त्रिभुवनेश्वरान् दितिस्त्वजनयद्दैत्यान् कश्यपस्यात्मसम्भवान्। दैत्यानां किल धर्मज्ञ पुरेयं सवनार्णवा सपर्वता महीवीर ते भवन् प्रभविष्णवः। निहत्यतांस्तु समरे विष्णुना प्रभविष्णुना देवानां वशमानीतं त्रैलोक्यमिदमव्ययम्। नैतदेको भवानेव करिष्यति विपर्ययम् सुरासुरैराचरितं तत्कुरुष्व वचो मम। एवमुक्तो दशग्रीवः प्रहृष्टेनान्तरात्मना चिन्तयित्वा मुहूर्तं वै बाढमित्येव सोऽब्रवीत्। स तु तेनैव हर्षेण तस्मिन्नः निवीर्यवान् वनं गतो दशग्रीवः सहतैः क्षणदाचरैः। त्रिकूटस्थः स तु तदा दशग्रीवो निशाचरः प्रेषयामास दौत्येन प्रहस्तं वाक्यकोविदम्। प्रहस्त शीघ्रं गच्छत्वं ब्रूहि नैरृतपुङ्गवं वचसा मम वित्तेशं सामपूर्वमिदं वचः। इयं लङ्कापुरी राजन् राक्षसानां महात्मनां त्वया निवेशिता सौम्य नैतद्युक्तं तवानघ। तद्भवान् यदि नो ह्यद्य दद्यादतुल विक्रम कृता भवेन्मम प्रीति धर्मश्चैवानुपालितः। स तु गत्वा पुरीं लङ्कां धनदेन सुरक्षिताम् अब्रवीत् परमोदारं वित्तपालमिदं वचः। प्रेषितोऽहं तव भ्रात्रा दशग्रीवेण सुब्रत त्वत्समीपं महाबाहो सर्वशस्त्रभृताम्बर। तच्छ्रूयतां महाप्राज्ञ सर्वशास्त्रविशारद वचनं मम वित्तेश यद्ब्रवीति दशाननः। इयं किल पुरी रम्या सुमालिप्रमुखैः पुरा भुक्तपूर्वा विशालाक्ष राक्षसैर्भीमविक्रमैः। तेन विज्ञाप्यते सोऽयं साम्प्रतं विश्रवात्मज तदेशादीयतां तात याचतस्तस्य सामतः। प्रहस्तादपि संश्रुत्य देवो वैश्रवणो वचः प्रत्युवाच प्रहस्तं तं वाक्यं वाक्यविदाम्बरः। दत्ता ममेयं पित्रा तु लङ्का शून्या निशाचरैः निवेशिता च मे रक्षो दानमानादिभिर्गुणैः। ब्रूहि गच्छ दशग्रीवं पुरीराज्यं च यन्मम तत्राप्येतन्महाबाहो भुङ्क्ष्व राज्यमकण्टकम्। अविभक्तं त्वया सार्धं राज्यं यच्चापि मे वसु एवमुक्त्वा धनाध्यक्षो जगाम पितुरन्तिकम्। अभिवाद्य गुरुं प्राह
रावणस्य यदीप्सितम् एष तात दशग्रीवो दूतं प्रेषितवान् मम दीयतां नगरी लङ्का पूर्वं रक्षो गणोषिता मयात्र यदनुष्ठेयम् तन्ममाचक्ष्व सुब्रत ब्रह्मर्षिस्त्वेव मुक्तोऽसौ विश्रवा मुनिपुङ्गवः प्राञ्जलिं धनदं प्राह शृणु पुत्रवचो मम दशग्रीवो महाबाहु रुक्तवान् मम सन्निधौ मया निर्भर्त्सितश्चासीत् बहुशोक्तः सुदुर्मतिः सक्रोधेन मया चोक्तो ध्वंससे च पुनः पुनः श्रेयोभियुक्तं धर्म्यं च शृणु पुत्रवचो मम वरप्रदानसम्मूढो मान्यामान्यं सुदुर्मतिः न वेत्ति मम शापाच्च प्रकृतिं दारुणां गतः तस्माद् गच्छ महाबाहो कैलासं धरणीधरं निवेशय निवासार्थं त्यक्त्वा लङ्कां सहानुगः तत्र मन्दाकिनी रम्या नदीनामुत्तमा नदी काञ्चनैः सूर्यसङ्काशैः पङ्कजैः संवृतोदका कुमुदैरुत्पलैश्चैव अन्यैश्चैव सुगन्धिभिः तत्र देवाः गन्धर्वाः साप्सरोरगकिन्नराः विहारशीलाः सततं रमन्ते सर्वदाश्रिताः न हि क्षमं तवानेने वैरं धनदरक्षसा जानीषे हि यथानेन लब्धः परमको वरः एवमुक्तो गृहीत्वा तु तद्वचः पितु गौरवात् सदारपुत्रः सामात्यः सबाहन धनो गतः प्रहस्तोऽथ दशग्रीवं गत्वा वचनमब्रवीत् प्रहृष्टात्मा महात्मानं सहामात्यं सहानुजम् शून्यासा नगरी लङ्का त्यक्त्वैनां धनदो गतः प्रविश्यतां सहास्माभिः स्वधर्मं तत्र पालय एवमुक्तो दशग्रीवः प्रहस्तेन महाबलः विवेश नगरीं लङ्कां भ्रातृभिः सबलानुगैः धनदेन परित्यक्तां सुविभक्तमहापथाम् आरुरोह सदेवारिः स्वर्गं देवाधिपो यथा स चाभिषिक्तः क्षणदाचरैस्तदा निवेशयामास पुरीं दशाननः निकामपूर्णा च बभूव सा पुरी निशाचरैर्नीलबलाः कोपमैः धनेश्वरस्त्वथ पितृवाक्यगौरवान्यवेशयच्छशि विमले गिरौ पुरीम् स्वलङ्कृतैर्भवनभरैर्विभूषिताम् पुरन्दरः स्वरिव यथामरावतीम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 11 सर्गः।